इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानंद झा। सम्प्रति मुख्यवार्ताः। भारतस्य औषध महानियन्त्रकेण वीजी सोमानिना अद्य आपत्स्थितौ सीरम इंस्टीट्यूट ऑफ इंडिया इति भारतीय रक्तोद संस्थानेन निर्मितस्य कोविशील्ड इति सूच्यौषधस्य भारत बायोटेक समवाय विनिर्मितस्य कोवैक्सीन इति कोविड प्रतिरोधि सूच्यौषधस्य च सीमित प्रयोगाय अनुमतिः प्रदत्ता। प्रधानमन्त्रिणा नरेन्द्रमोदिना ट्वीट माध्यमेन वैज्ञानिकाः प्रशंसिताः, अपि च तेन कोविड-19 इति वैश्विक संक्रमणं पराङ्मुखीकर्तुं महत्वपूर्ण पदक्षेपपरः एतन्निर्णयः प्रतिपादितः। प्रशासनं कृषक संघटनानि च अन्तरा श्वः नवदिल्ल्याम् अग्रिमस्तरीयाः वार्ताः सम्पत्स्यन्ते। देशे कोविड रोगिणां स्वस्थतामितिः प्रवर्ध्य प्रतिशतं 96.1 संवृत्ता। अपि च कश्मीरोपत्यकायां लद्दाख क्षेत्रे च अल्पमात्रायां हिमपातः समजायत। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवत्यः भवन्तोऽपि च अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु यथोक्तरीत्या। अथ वार्ताः विशदीकृत्य। भारतस्य औषध महानियन्त्रकेण वीजी सोमानिना अद्य आपत्स्थितौ सीरम इंस्टीट्यूट ऑफ इंडिया इति भारतीय रक्तोद संस्थानेन निर्मितस्य कोविशील्ड इति सूच्यौषधस्य भारत बायोटेक समवाय विनिर्मितस्य कोवैक्सीन इति कोविड प्रतिरोधि सूच्यौषधस्य च सीमित प्रयोगाय अनुमतिः प्रदत्ता। श्रीमता सोमानिना प्रोक्तं यत् उभयोः सूच्यौषधयोः आपत्कालिकोपयोगार्थं विशेषज्ञ समितेः अनुमोदनानन्तरं केन्द्रीयौषध मानक नियन्त्रण संघटनेन स्वीकृतिः प्रदत्ता। तेन सबलं व्याहृतं यत् सूच्यौषधद्वयमपि पूर्णतः सुरक्षितं वर्तते। भारतस्य औषध महानियन्त्रकेण कोविशील्ड कोवैक्सीन इति द्वयोः कोरोना संक्रमण प्रतिरोधि सूच्यौषधयोः आपत्कालिकानुमति प्रयोगाय साहमत्यं प्रकटिते सति प्रधानमन्त्रिणा नरेन्द्रमोदिना ट्वीट सन्देशमाध्यमेन वैज्ञानिकाः प्रशंसिताः, अपि च कोविड-19 इति वैश्विक संक्रमणं पराङ्मुखीकर्तुं महत्वपूर्ण पदक्षेपपरः एतन्निर्णयः प्रतिपादितः। अमुना प्रत्यपादि यत् भारतीय रक्तोद संस्थान भारत बायोटेक इत्येतयोः समवाययोः संक्रमण प्रतिरोधि सूच्यौषधिभ्यां प्रयोगानुमतिः प्राप्ते सति राष्ट्रं जवीयस्या गत्या कोरोना संक्रमणाद् मुक्तं भविष्यति। श्रीमोदिना ट्वीट माध्यमेन देशवासिनः वैज्ञानिकाश्च वर्धापिताः। तेन कोरोना संक्रमणं विरुध्य संघर्षे अयं निर्णायकः कालः प्रतिपादितः। प्रधानमन्त्री नरेन्द्रमोदी अवादीत् यत् भारते विनिर्मितयोः कोरोना संक्रमण प्रतिरोधि सूच्यौषधयोः आपत्कालिकानुप्रयोगानुमत्या प्रत्येकं भारतीयो गर्वानुभवं करोति। तेन सबलम् अवादि यत् एतन्निर्णयः आत्मनिर्भर भारताभियानाय अस्माकं वैज्ञानिकानां प्रतिबद्धतां प्रमाणयति, ये कारुण्यभावेन स्वीय कर्मणि सन्ति अनवरतं संलग्नाः। प्रधानमन्त्रिणा कोरोना मुक्तदिशि चिकित्सकेभ्यः, स्वास्थ्यकर्मिभ्यः, वैज्ञानिकेभ्यः, आरक्षिकेभ्यः, स्वच्छताकर्मिभ्यश्च कार्तज्ञं प्रकटितम्। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्री डॉक्टर हर्षवर्धनः स्पष्ट्यकरोत् यत् भारतीय रक्तौद संस्थानस्य कोविशील्ड अपि च भारत बायोटेक समवायस्य कोवैक्सीन इत्येतयोः संक्रमण प्रतिरोधि सूच्यौषधयोः आपत्कालिकानुप्रयोगाय अनुमति प्राप्ते सति सूच्यौषधाय भारतीया प्रतीक्षा अवसानताम् एति। देशे कोविड रोगिणां स्वस्थतामितिः प्रवर्ध्य प्रतिशतं 96.1 संवृत्ता। विगते अहोरात्रावधौ 63,920 जनाः अस्माद् रोगाद् विमुक्ताः।
स्वास्थ्य मंत्रालयस्य अनुसारि संक्रमण मुक्तानां संख्या समेध्य सम्प्रति 10,300,720 नवनवतिलक्षमिता संजातास्ति। साम्प्रतं 20,247,740,200 कोविड रोगिणः विभिन्न स्थलेषु उपचर्यन्ते। कोरोनाजन्य मृत्युमितिरपि अनुदिनम् अपचीयतेतराम्। भारते कोविड-19 संक्रमणाद् मृत्युमुपगतानां जनानां प्रतिशतता सम्प्रति 1.4 विद्यते, या हि विश्वस्य अन्यदेशापेक्षया सर्वतो न्यूनास्ति। विगते 24 होरावधौ 17,200 कोरोनाग्रस्ताः मृत्युमुपयाताः। अधुनावधि देशे कोरोना कारणात् 35,450,000 जनाः मृत्युम् उपगताः। भारतीयायुर्विज्ञानानुसन्धान परिषदः अनुसारि इदानीं यावत् देशे 48,00,000,017 कोटिमितानि कोरोना परीक्षणानि जातानि। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रशासनं कृषक संघटनानि च अन्तरा श्वः नवदिल्ल्याम् अग्रिमस्तरीयाः वार्ताः सम्पत्स्यन्ते। इतः प्राक् गतमासस्य 30तमे दिनाङ्के षष्ठस्तरीयः वार्ताक्रमः आसीत् समनुष्ठितः। वार्ताक्रमे केन्द्रीयः कृषि कृषक कल्याण मन्त्री नरेन्द्र सिंह तोमरः कृषक संघटनानि समाश्वासयत् यत् केन्द्र प्रशासनं तदीयाः समस्याः समाधातुम् अस्ति प्रतिबद्धम्। एतदर्थम् उभयदले संवादार्थम् एकस्मिन् मञ्चे तिष्ठेताम्। तेन स्पष्टीकृतं यत् 4 विषयेषु संवादोऽनुष्ठिते सति विषयद्वयं साधितम् अस्ति अस्माभिः। विषयद्वये एकः जलवायु सम्बद्धपरः अध्यादेशः, अपरश्च विद्युद्विधिः। श्रीतोमरः कृषकान् सबलं समाश्वासयत् यत् न्यूनतम समर्थन मूल्यं, कृषि विपणि सम्बद्ध व्यवस्था च यथावस्थं स्थास्येते। कृषिमन्त्रिणा स्पष्टीकृतं यत् केन्द्र प्रशासनं मुक्त मनसा चर्चायै कृषकाणां समस्याः समाधातुं च संकल्पबद्धम् अस्ति। भारतस्य 51तमः अन्ताराष्ट्रिय चलच्चित्र समारोहः आगामि 16 दिनाङ्कादारभ्य 24 दिनाङ्कं यावत् गोवा राज्ये समायोक्ष्यते। थॉमस विंटरबर्ग इत्यस्य अनदर राउंड इति चलच्चित्र प्रदर्शन पूर्वकम् अयं चलच्चित्र समारोहः समारप्स्यते। अवधेयं तथ्यमिदं यत् कान चलच्चित्रोत्सवे सर्वश्रेष्ठाभिनेत्री पुरस्कार विजेत्रा अभिनीतं चलच्चित्रमिदं गोवायां प्रदर्शितेषु सर्वश्रेष्ठ चलच्चित्रेषु वर्तते अन्यतमम्। चलच्चित्र समारोहेऽस्मिन् वैश्विक प्रदर्शन पूर्वकं सन्दीप कुमारेण निर्देशितं मेहरुन्निसा इत्याख्यं चलच्चित्रं प्रदर्शयिष्यते। कश्मीरोपत्यकायां लद्दाख क्षेत्रे च अल्पमात्रायां हिमपातः समजायत, अपरतः जम्मू संभागे वृष्टिः अजायत। अन्ते मुख्यवार्ताः। भारतस्य औषध महानियन्त्रकेण वीजी सोमानिना अद्य आपत्स्थितौ सीरम इंस्टीट्यूट ऑफ इंडिया इति भारतीय रक्तोत संस्थानेन निर्मितस्य कोविशील्ड इति सूच्यौषधस्य भारत बायोटेक समवाय विनिर्मितस्य कोवैक्सीन इति कोविड प्रतिरोधि सूच्यौषधस्य च सीमित प्रयोगाय अनुमतिः प्रदत्ता। प्रधानमन्त्रिणा ट्वीट माध्यमेन वैज्ञानिकाः प्रशंसिताः। प्रशासनं कृषक संघटनानि च अन्तरा श्वः नवदिल्ल्याम् अग्रिमस्तरीयाः वार्ताः सम्पत्स्यन्ते। देशे कोविड रोगिणां स्वस्थतामितिः प्रवर्ध्य प्रतिशतं 96.1 मिता, अपि च कश्मीरोपत्यकायां लद्दाख क्षेत्रे च अल्पमात्रायां हिमपातः समजायत। इति वार्ताः।